ज्योत्स्नायै चेन्दुरूपिण्यै शिवायै सततं नमः। अतिसौम्यातिरौद्रायै नतास्तस्यै नमो नमः। नमो जगत्प्रतिष्ठायै देव्यै कृत्यै नमो नमः। या देवी सर्वभूतेषु विष्णुमायेति शक्तिता नमस्तस्यै नमः। नमस्तस्यै नमः। नमस्तस्यै नमो नमः। ओम सर्वे वै देवा देवीमुपतस्थुः काशी त्वं महादेवीति सा ब्रवीतु अहं ब्रह्मस्वरूपिणी मत्तः प्रकृतिपुरुषात्मकं जगत् शून्यं च अहमानन्दानानन्दौ अहं विज्ञानाविज्ञाने अहं ब्रह्मा ब्रह्मनिवेदितव्ये अहं पञ्चभूतान्यपञ्चभूतानि अहमखिलं जगत् वेदोऽहमवेदोऽहं विद्याहमविद्याहम् अजाहमनजाहम् अथश्चोर्ध्वं च तिर्यक्चाहम् अहं रुद्रेभिर्वसिभिश्चरामि अहमादित्यैरुतविश्वदेवैः अहं मित्रावरुणा बुभौ बिभर्मि अहमिन्द्राग्नि अहमश्विना बुभौ अहं सोमं त्वष्टारं पूषणं भगं दधामि अहं विष्णुमुरुक्रमं ब्रह्माणमुत प्रजापतिं दधामि अहं दधामि द्रविणं विष्मते सुप्राव्ये यजमानाय सुन्वते अहं राष्ट्री संगमनी वसूनां जिगदिशि प्रथमा जग्नियानाम् अहं सुवे पितरमस्य मूर्धन्मम यो निरप्स्वन्तः समुद्रे य एवं वेद सदैवीं सम्पदमाप्नोति ते देवा ब्रुवन् नमो देव्यै महादेव्यै शिवायै सततं नमः। नमः प्रकृत्यै भद्रायै नियताः प्रणता स्मताम् तामग्निवर्णान् तपसा ज्वलन्तीं वैरोचनीं कर्मफलेषु दुष्टां दुर्गां देवीं शरणं प्रपद्यामहे शुरार्नाशयित्यै ते नमः। देवीं वागमतीं तदेवास्तां विश्वरूपाः पशवो वदन्ति शानो मन्द्रेशमूर्जं दुहाना धेनुर्वास्मानुपतिष्ठु तैतु कालरात्रीं ब्रह्मस्तुतां वैष्णवीं स्कन्दमातरम् सरस्वतीमजितं दक्षजुहितरं नमामः पावनां शिवां महालक्ष्मी च विद्महे सर्वशक्त्यै च धीमहि तन्नो देवी प्रचोदयात्। अदितिर्यजनिष्ठदक्षया दुहिता तवा तां देवा अन्वजायन्त भद्रा अमृतबन्धवः कामो योनिः कमला वज्रपाणिः गुहाहसा मातरिश्वा भ्रमिन्द्रः पुनर्गुहा सकला मायया च पुरुच्यैषा विश्वमातादिविद्योम् एषात्मशक्तिः एषा विश्वमोहिनी पाशाङ्कुशधर्भानधरा एषा श्रीमहाविद्या य एवं वेद स शोकं तरति नमस्ते अस्तु भगवति मातरस्मान् पाहि सर्वतः। सैषाष्टौ वसवः सैषैकादश रुद्राः सैषा द्वादशादित्याः सैषा विश्वे देवाः सोमपा असोमपाश्च सैषा यातुधाना असुरा रक्षांसि पिशाचा यक्षाः सिद्धाः सैषा सत्वरजस्तमांसि सैषा ब्रह्म विष्णुरुद्ररूपिणी सैषा प्रजापतीन्द्रवनवः सैषा ग्रहनक्षत्रज्योतींषि कलाकाष्ठादिकालरूपिणी तामहं प्रणोमि नित्यं पापापहारिणीं देवीं भुक्तिमुक्तिप्रदायनीं
अनन्तां विजयां शुद्धां शरण्यां शिवदां शिवां वियतीकारसंयुक्तं वीतिहोत्रसमन्वितम् अर्धेन्दुलसितं देव्या बीजं सर्वार्थसाधकम् एवमेकाक्षरं ब्रह्म यतयः शुद्धचेतसः धियायन्ति परमानन्दमयाज्ञारामुराशयः वाङ्माया ब्रह्मसूस्तस्मात् षष्ठं वक्त्रसमन्वितम् सूर्यो वामश्रोत्रबिन्दुसंयुक्तश्चात्रतीजकः नारायणेन सम्मिश्रो वायुश्चाधरयुक्ततः विच्चेन वार्णकोर्णस्यान्महदानन्ददायकः हृत्पुण्डरीकमध्यस्थां प्रातः सूर्यसमप्रभाम् पाशां कुशधरां सौम्यां वरदाभयहस्तकां त्रिनेत्रां रक्तवसनां भक्तकाम दुघां भजे नमामि त्वां महादेवीं महाभयविनाशिनीं महादुर्गप्रशमनीं महाकारुण्यरूपिणीं यस्याः स्वरूपं ब्रह्मादयो न जानन्ति तस्मादुच्यते ज्ञेया यस्या अन्तो न लभ्यते तस्मादुच्यते अनन्ता यस्या लक्ष्यं नोपलक्ष्यसे तस्मादुच्यते अलक्ष्या यस्या जननं नोपलभ्यते तस्मादुच्यते अजा एकैव सर्वत्र वर्तते तस्मादुच्यते एका एकैव विश्वरूपिणी तस्मादुच्यते नैका अत एवोच्यते ज्ञेयानन्ता लक्ष्या जैकानैकेति मन्त्राणां मातृका देवी शब्दानां ज्ञानरूपिणी ज्ञानानां चिन्मयातीता शून्यानां शून्यसाक्षिणी यस्याः परतरं नास्ति सैषा दुर्गा प्रकीर्तिता तां दुर्गां दुर्गमां देवीं दुराचारविघातिनीं नमामि भवभीतोऽहं संसारात् नवतारिणीम् इदमथर्वशीर्षं यो धीते स पञ्चार्थवशीर्षजपफलमाप्नोति इदमथर्वशीर्षमज्ञात्वा योर्जां स्थापयति शतलक्ष्यं प्रजप्त्वापि सोच्चासिद्धिं न विन्दति शतमष्टोत्तरं चाश्च पुरश्चर्यामिति स्मृतः दशवारं पठेद्यस्तु सद्यः पापैः प्रमुच्यते महादुर्गानुदृति महादेव्याः प्रसादतः सायमधीयानो दिवसकृतं पापन्नाशयति प्रातरधीयानो रात्रिकृतं पापन्नाशयति सायं प्रातः प्रयुञ्जानो अपापो भवति निशीथे तुरीयसंध्यायां जप्त्वा वाक्सिद्धिर्भवति नूतनायां प्रतिमायां जप्त्वा देवता सान्निध्यं भवति प्राणप्रतिष्ठायां जप्त्वा प्राणानां प्रतिष्ठा भवति भौमास्मिन्यां महादेवी सन्निधौ जप्त्वा महामृत्युं तरति स महामृत्युं तरति य एवं वेद।